ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ प्रथमोऽध्यायः चतुर्थः पादः। अथ प्रथमोऽध्यायः चतुर्थः पादः। कारके कारके ध्रुवम् अपाये अपादानम् ध्रुवम् अपाये अपादानम् भीत्रार्थानां भयहेतुः भीत्रार्थानां भयहेतुः पराजेरसोढः पराजेरसोढः वारणार्थानामीप्सितः वारणार्थानामीप्सितः अन्तर्धो येनादर्शनमिच्छति अन्तर्धो येनादर्शनमिच्छति आख्यातोपयोगे आख्यातोपयोगे जनिकर्तुः प्रकृतिः जनिकर्तुः प्रकृतिः भुवः प्रभवः भुवः प्रभवः कर्मणा यमभिप्रैतिससम्प्रदानम् कर्मणा यमभिप्रैतिससम्प्रदानम् रुच्यर्थानां प्रीयमाणः रुच्यर्थानां प्रीयमाणः श्लाघन्नं स्ताशपान्नीप्स्यमानः श्लाघन्निस्थाशपान्निप्स्यमानः धारेरुत्तमर्णः धारेरुत्तमर्णः स्पृहेरीप्सितः स्पृहेरीप्सितः क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः क्रुधद्रुहोरुपसृष्टयो कर्म क्रुधद्रुहोरुपसृष्टयोः कर्म राधीक्ष्योर्यस्य विप्रश्नः राधीक्ष्योर्यस्य विप्रश्नः प्रत्याङ्भ्यां शुवः पूर्वस्य कर्ता प्रत्याङ्भ्यां शुभपूर्वस्य कर्ता अनुप्रतिगृणश्च अनुप्रतिगृणश्च साधकतमं करणम् साधकतमं करणम् दिवः कर्म च दिवः कर्म च
परिक्रयणे सम्प्रदानमन्यतरस्य परिक्रयणे सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् आधारोऽधिकरणम् अधिशींस्तासां कर्म अधिशींस्थासां कर्म अभिनिविशश्च अभिनिविशश्च उपान्वद्भ्यां वसः उपान्वद्भ्यां वसः कर्तुरीप्सिततमं कर्म कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् तथा युक्तं चानीप्सितम् अकथितं च अकथितं च अकर्मधातुर्योगे देशकालो भावो गन्तव्यो द्वा च कर्म इति वाच्यम् अकर्मकधातुभिर्योगे देशकालो भावो गन्तव्यो द्वा च कर्म इति वाच्यम् गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् अनिकर्ता सनौ गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामनिकर्ता सनौ ऋघ्रोरन्यतरस्याम् ऋघ्रोरन्यतरस्याम् अभिवादिदृशोरात्मने पदे वाच्यम् अभिवादिदृशोरात्मने पदे वेत्ति वाच्यम् स्वतन्त्रः कर्ता स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च तत्प्रयोजको हेतुश्च अथ द्वितीयोऽध्यायः तृतीयः पादः अथ द्वितीयोऽध्यायः तृतीयः पादः अनभिहिते अनभिहिते कर्मणि द्वितीया कर्मणि द्वितीया उपसर्वतसो कार्यादिगुपर्यादिषु त्रिषु द्वितीयां व्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते उभसर्वतसो कार्यादिगुपर्यादिषु त्रिषु द्वितीयां व्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते अभितः परितः समया निकषाः प्रतियोगेषु अभितः परितः समयानिकषाः प्रतियोगेषु तृतीया च होश्छन्दसि तृतीया च होश्छन्दसि अन्तरारन्तरेण युक्ते अन्तरान्तरेण युक्ते कालाध्वनोरत्यन्तसंयोगे कालाध्वनोरत्यन्तसंयोगे अपवर्गे तृतीया अपवर्गे तृतीया सप्तमी पञ्चम्योकारकमध्ये सप्तमी पञ्चम्योकारकमध्ये कर्मप्रवचनीययुक्ते द्वितीया कर्मप्रवचनीययुक्ते द्वितीया यस्मादधिकं यस्य च ईश्वरवचनं तत्र सप्तमी यस्मादधिकं यस्य च ईश्वरवचनं तत्र सप्तमी पञ्चम्यपां परिभिः पञ्चम्यपां परिभिः प्रतिनिधिप्रतिदाने च यस्मात् प्रतिनिधिप्रतिदाने च यस्मात् गत्यर्थकर्मणि द्वितीया चतुर्थ्यो ज्येष्ठायामनध्वनि गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ ज्येष्ठायाम् अनध्वनि चतुर्थी सम्प्रदाने चतुर्थी सम्प्रदाने तादर्थ्ये चतुर्थी वाच्या तादर्थ्ये चतुर्थी वाच्या हितयोगे च हितयोगे च क्रियार्थोपपदस्य च कर्मणि स्थानिनः क्रियार्थोपपदस्य च कर्मणि स्थानिनः समर्था च भाववचनात् तुमर्था च भाववचनात् नमः स्वस्ति स्वाहा स्वदालम्बषद्योगा च नमः स्वस्ति स्वाहा वषड्योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया कर्तृकरणयोस्तृतीया प्रकृत्या दिव्य उपसङ्ख्यानम्
प्रकृत्यादिभ्युपसङ्ख्यानम् सह युक्ते प्रधाने सहयुक्ते प्रधाने येनाङ्गविकारः येनाङ्गविकारः इत्थम्भूतलक्षणे लक्षणे इत्थं भूतलक्षणे संयोन्यतरस्यां कर्मणि अन्योन्यतरस्यां कर्मणि हेतौ हेतौ अकर्तृयुणे पञ्चमी अकर्तर्ऋणे पञ्चमी विभाषा गुणे स्त्रियाम् विभाषागुणे स्त्रियाम् षष्ठी हेतुप्रयोगे षष्ठी हेतुप्रयोगे सर्वनाम्नस्तृतीया च सर्वनाम्नस्तृतीया च निमित्तपर्यायप्रयोगे सर्वासां प्रायदर्शनम् निमित्तपर्यायप्रयोगे सर्वासां प्रायदर्शनम् अपादाने पञ्चमी अपादाने पञ्चमी अन्यारादितरते दिक्शब्दांशोत्तरपदाजागी युक्ते अन्यारादितरशब्दांशोत्तरपदाजाहि युक्ते उत्तरपदाजाहि युक्ते षष्ट्यतसर्थप्रत्ययेन षष्ट्यर्थसर्थप्रत्ययेन येन पा द्वितीया येन पा द्वितीया पृथक् विना नानाभिस्तृतीयान्यतरस्याम् पृथक् विना नानाभिस्तृतीयान्यतरस्याम् करणे च स्तोकाल्पकृच कतिपयस्य सत्त्ववचनस्य करणे च स्तोकाल्पकृच कतिपयस्यात्ववचनस्य दूरान्तिकार्तैः षष्ट्यन्यतरस्याम् दूरान्तिकार्चैष्टन्यतरस्याम् सप्तम् दुरान्तिकार्तेभ्यो द्वितीया च दूरान्तिकार्थेभ्यो द्वितीया च सप्तम्यधिकरणे च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणम् यस्य च भावेन भावलक्षणम् षष्ठी चानादरे षष्ठीचानादरे स्वामीश्वराधिपतिदायाद साक्षिप्रतिभू प्रसूतैश्च स्वामीश्वराधिपतिदयाद साक्षी प्रतिभूप्रसूतैश्च आयुक्तकुशलाभ्यां च सेवायाम् आयुक्तकुशलाभ्यां च सेवायाम् यतश्च निर्धारणम् यतश्च निर्धारणम् पञ्चमी विभक्ते पञ्चमी विभक्ते साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः प्रसिद्धोत्सुकाभ्यां तृतीया च प्रसिद्धोत्सुकाभ्यां तृतीया च नक्षत्रे च लुपि नक्षत्रे च लुपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा सम्बोधने च सामन्त्रितम् एकवचनं सम्बुद्धिः एकवचनं सम्बुद्धिः षष्ठी शेषे षष्ठी श्रेष्ठे ज्ञो विदर्थस्य करणे विदर्थस्य करणे अधिगतदयेषां कर्मणि अधिगतदयेषां कर्मणि कृञः प्रतियत्ने प्रतियत्ने दुजार्तानां भाववचनानामज्वलेः रुजानार्थानां भाववचनानामज्वरेः आशिषीनाथः आशिषीनाथः जासि निप्रहरनाटक्रातपिशामिंसायाम् जासि निप्रहरनाटक्रातपिशां हिंसायां व्यवहृपणोः समर्थयोः व्यवकृपणो समर्थयोः
दिवस्तदर्थस्य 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 विभाषोपसर्गे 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 द्वितीया ब्राह्मणे द्वितीया द्वितीया ब्राह्मणे ब्राह्मणे प्रेष्यभ्रुवोर्हविषो विदेवता सम्प्रधाने प्रेष्य भ्रुवोर्हविषो प्रेष्यभ्रुवोर्हविषो देवता देवता सम्प्रदाने सम्प्रदाने द्विति चतुर्थ्यर्थे बहुलं छन्दसि चतुर्थ्यर्थे चतुर्थ्यर्थे बहुलं बहुलं छन्दसि यजेश्च करणे यजेश्च च करणे करणे कृत्वोक्तप्रयोगे कालेऽधिकरणे कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कालेऽधिकरणे कर्तृकर्णयो कृति कर्तृकर्मणो कृते कृति कर्तृकर्मणो कृति क्षम्यताम् कर्तृकर्मणो कर्तृकर्मणो कृते कृति उभयप्राप्तौ कर्मणि उभयप्राप्तौ उभयप्राप्तौ कर्मणि कर्मणि तस्य च वर्तमाने तस्य च तस्य च वर्तमाने वर्तमाने अधिकरणवाचिनश्च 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 न लोकाव्ययनिष्ठा खलर्थतृणाम् न न लोकाव्ययनिष्ठा लोकाव्ययनिष्ठा खलर्ततॄणाम् खलर्ततॄणाम् अमेरनिषेधः कमेरनिषेधः कमेरनिषेधः अचेनोर्भविष्यदाधमर्ण्ययोः अकेनो अकेनोर्भविष्यदाधमर्ण्ययोः भविष्यदानयोः कृत्यानां कर्तरि वा कृत्यानां कृत्यानां कर्तरि वा कर्तरि वा तुल्यार्थैरतलोपमाभ्यां तृतीयान्यतरस्याम् तुल्यार्थैरतुलोपमाभ्यां तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्याम् तृतीयान्यन्यतरस्याम् चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः चतुर्थी चतुर्थी च चाशिष्यमद्रभद्रकुशलसुखार्तहितैः शिष्यमद्रभद्रकुशलसुखार्थहितैः इति पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य तृतीयः पादः इति इति पाणिनीयसूत्रपाठे पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य द्वितीयाध्यायस्य तृतीयः तृतीयः पादः पादः हम्म। गतिबुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकानाम् अनिकर्ता सनौ इति सूत्रेण अनिकर्तुः कर्मसंज्ञा भवति कर्मणि प्रयोगे वार्तिकेन बुद्ध्यर्थक पक्षार्थक शब्दकर्मकानां धातूनां विषये प्रधानकर्म इत्युक्ते प्रयोज्य कर्तुः प्रधानकर्मत्वम् अस्ति तत् विकल्पेन उक्तं भवति उक्तं चेत् प्रथमा अनुक्तं चेत् द्वितीया यदि उक्तं तर्हि गौणकर्मणः प्रथमा विभक्तिः द्वितीया विभक्तिः अनुक्तत्वात् यदि प्रधान कर्म अनुक्तं भवति तर्हि गौणकर्मणः प्रथमा विभक्तिः भवति इति दृष्टं गणेश महोदय भवता पृष्टं गतवर्गे चास् धातोः रूपं कथं भवति चास् इति विकर्मक विकर्मक धातु धातुः धातु अस्ति अन्यन्तरूपं कर्तरि यथा गुरुः शिष्यम् अथवा वेदं शिष्याय वेदं शास्ति वेदं शास्ति शास् इति द्विकर्मक धातु अत्र प्रधानकर्म अत्र न तु क्षम्यतां न तु प्रधान कर्तरिवाक्यमस्ति अत्र कर्तरिवाक्यं तत्र प्रधानकर्म अस्ति प्रधानकर्म चास् शि इति शब्दकर्मक धातु शब्दकर्मणः शब्दकर्मकानां शब्दकर्म भवति वेदं
वेदः वेदः प्रधानकर्म वेदं वेद कर्म भवति प्रधानकर्म गौणकर्म शिष्य शिष्यः शिष्य शिष्य शिष्यम् अथवा विकल्पेन शिष्याय केन सूत्रेण शिष्याय इति विकल्पेन चतुर्थी केन सूत्रेण शिष्यमिति विकल्पेन शिष्यमिति गुरुः शिष्याय वेदं शास्ते इत्येव वाक्यम् वेद इति प्रधानकर्म शास्धातुः विकर्मकधातुः तस्य प्रधानकर्म भवति वेद इति शब्दः वेदशब्दः अस्मिन् वाक्ये शिष्याय एव भवति सम्प्रदाने चतुर्थी इति सूत्रेण किन्तु शिष्यम् अपि भवति केन सूत्रेण अकथितं च अकथितं च इति सूत्रेण अकथितम् अविवक्षितस्य कर्मसंज्ञा भवति कर्मत्वात् द्वितीया विभक्तिः गुरुः शिष्यं वेदं शास्ते अथवा गुरुः शिष्याय वेदं शास्ते अवगम्यते अहं शिष्य ण्यन्तरूपे शास्धातोः निजन्तरूपं शासयति अथवा शासयते निचश्च इति सूत्रेण तत्र विप्राये क्रियाफले निचश्च इति सूत्रेण उभयपदी भवति अतः शासयति अथवा शासयते ईश्वरः प्रयोजककर्ता प्रयोज्यकर्ता अत्र गुरु भवति तत् गुरु अत्रापि शासयति इति शासयति निजन्तरूपं गतिबुद्धि प्रत्यवसानात् शब्दकर्म अकर्मकाणाम् अनिकर्ता समौ इति सूत्रेण अनिकर्तुः का विभक्तिः भवति अनिकर्तुः का संज्ञा भवति कर्मसंज्ञा अनभिगिते कर्मणि द्वितीया सूत्रेण द्वितीया विभक्ति ईश्वरः गुरुं शासयति वेदं शासयति वेदं तु कर्म एव कर्तुः ईप्सितं कर्म अतः कर्मत्वात् अनभिगिते कर्मणि द्वितीया कस्मै अथवा कं विकर्मक धातुः किल अतः शिष्यं वा शिष्याय शिष्यम् अथवा शिष्याय भवितुम् अर्हति किन्तु प्रमाणं नास्ति चिन्तयामि शिष्याय सम्यक् भवति शिष्याय सम्प्रदाने चतुर्थी कस्मै शिष्याय शिष्यम् इति भवति वा न भवति इति तदर्थं किमपि प्रमाणं नास्ति यदि शिष्यम् अपि स्वीकुर्मः तदा शिष्यम् इति भवति अकथितं च इति सूत्रेण विकर्मकधातोः गौणकर्मणः विकल्पेन कर्मत्वं विष्यते किन्तु अत्र विकर्मकधातोः निजन्तरूपं सर्वे निजन्त धातः द्विकर्मक एव भवति यद्यपि शास्त्रातुः अपि सकर्मक धातुः निजन्तरूपे तस्य द्विकर्मत्वम् अस्ति अतः शिष्यं भवति वा न भवति इति वक्तुं न शक्यते यदि भवति चेत् शिष्यम् अथवा शिष्याय किन्तु शिष्याय इति सम्यक् भवति चिन्तयामि प्रमाणं नास्ति तदर्थं मया कुत्रापि दृष्टान्तं न दृश्यते यदि शिष्यमपि स्वीकुर्मः तर्हि वाक्यं भवति एतावत् ईश्वरः गुरुं शिष्यं वेदं
शासयति अथवा शिष्याय शासयति अथवा शासयते। इदानीं कर्मणि वाच्यं शास्यते केन? ईश्वरेण ईश्वरेण प्रयोज्य कर्तुः अनभिहितत्वात् कर्तृकरणयोः तृतीया। शास् धातुः अकर्मक धातुः, अतः बुद्ध्यर्थक भक्षार्थक शब्दकर्मक धातूनां निजन्त प्रयोगे प्रयोज्य कर्तुः इत्युक्ते प्रधानकर्मणः विकल्पेन वक्तानुसारं कर्मत्व इष्यते। वक्तानुसारम्। अतः अत्र वेदः इति कर्म, गौणकर्म। गौणकर्मणः अभिहितत्वम् अस्ति, अतः वेदः शास्यते। यदि गौणकर्मणः गौणकर्म अभिहितं भवति तर्हि प्रधानकर्म अनुक्तं भवति द्वितीया विभक्तिः। ईश्वरेण गुरुं शिष्यम् अथवा शिष्याय, अत्रापि शिष्याय सम्यक् भवति, शिष्याय वेदः शास्यते। अथवा यदि प्रधानकर्म अभिहितं भवति तर्हि ईश्वरेण गुरुः शिष्याय वेदं शास्यते इति रूपम्। अत्र शिष्यं भवति वा न भवति इति चिन्तनीयम्। तदर्थं किमपि प्रमाणं नास्ति। शिष्याय सम्यक् भवति इति चिन्तयामि। तत् वाक्यम् एतावत् भवति। अवगच्छन्ति वा? आं सत्यं। Yes. इदानीं एतां मञ्जुषां पश्यामः। अत्र यत् पूर्वमुक्तं तस्य साररूपेण दत्तः अस्ति। पार्वतीजी भवति एकम् उदाहरणं पठामः। भवति बुद्ध्यर्थकधातुः। बुद्ध्यर्थकधातवः कर्तरीप्रयोगे पिता माणवकं धर्मं बोधयति। तत्र माणवकः प्रधानकर्म, धर्म गौणकर्म। कर्मणि प्रयोगे पित्रा माणवकः धर्मं बोध्यते, अथवा पित्रा माणवकं धर्मः बोध्यते। बोधयति बुद्धातोः ण्यन्तप्रयोगे निजन्तरूपम्। पिता माणवकम्, अत्र किं प्रधानकर्म किं गौणकर्म? पिता धर्मं प्रधानकर्म। न धर्म प्रधानकर्म वा? प्रयोज्यकर्ता मानवक अनिकर्ता सनौ इति सूत्रेण अनिकर्तुः कर्मत्वं भवति। कर्मत्वात् अनभिहिते कर्मणि द्वितीया इति मानवकम्। बोधयति इति निजन्तधातुरूपं द्विकर्मकत्व इव भवति। अतः द्विकर्म अस्ति। मानवक धर्म, मानवक प्रधानकर्म, धर्म गौणकर्म। अतः कर्मणि प्रयोगे प्रधानकर्मणः अभिहितत्वं विकल्पेन भवति। यदि प्रधानकर्म अभिहितं भवति तर्हि गौणकर्म अनुक्तं भवति। यदि गौणकर्म उक्तं भवति प्रधानकर्म अनुक्तं भवति किल? मानवक प्रधानकर्म, धर्म गौणकर्म। मया अत्र
लिखितं किल प्रधानकर्म मानवक गौणकर्म धर्म बुद्ध धातुः कारिकायां दत्तः अस्ति किल बुद्ध्यर्थक पक्षार्थक शब्दकर्मक धातूनां विषये विकल्पेन प्रयोज्यकर्तुः उक्तं भवति। यदि उक्तं तर्हि प्रथम अनुक्तं चेत् द्वितीय। अतः पित्रा मानवकः धर्मं बोध्यते इति एकं रूपम् अथवा पित्रा मानवकं धर्मः बोध्यते इति अन्यरूपम्। तद्वदेव द्वितीयवाक्यं पठतु अवगच्छन्ति वा? पिता मानव अन्यन्तप्रयोगे वाक्यं किम् अस्ति तत् दृष्ट्वा प्रधानकर्मकः प्रधानकर्मणः उक्तं वा अनुक्तं वा इति निर्धरित्वा उत्तम इति द्रष्टव्यम्। उक्तं चेत् प्रथम अनुक्तं चेत् द्वितीय। अन्यन्तप्रयोगे वाक्यस्य प्रयोगः किं भवति महोदय? पिता अन्यन्त माणवकं अन्यन्तप्रयोगे पिता माणवकं धर्मं बोधयति निजन्तप्रयोगः। यदि निजन्तः नास्ति चेत् मानवकः धर्मं बोधति। माणवकः धर्मं बोधति। So dharma is the pradhana karma. Okay. धर्म गौण कर्म निजन्त प्रयोगे धर्म गौण कर्म भवति। प्रधान कर्म प्रयोज्य कर्तुः प्रधान कर्मत्वम् अस्ति। Okay. तदेव अस्माभिः दृष्टं पूर्वं किल प्रयोज्य कर्तुः प्रधान कर्मत्वम्। अन्यन्त प्रयोगे वाक्यं मानवकः धर्मं बोधति। यन्त प्रयोगे पिता मानवकं प्रयोज्य कर्तुः प्रधान कर्मत्वं विशते। अतः कर्मत्वात् द्वितीय। धर्म अपि अस्ति धर्मं। पिता मानवकं बोधयति धर्मं बोधयति। कारिका द्वारा ज्ञातुं शक्यते किं प्रधान कर्म किं गौण कर्म इति। कारिकायाम् उक्तमस्ति प्रयोज्यकर्तुः प्रधान कर्म भवति। अतः प्रधान कर्म मानवक गौण कर्म धर्म इति। कारिका द्वारा ज्ञातुं शक्यते। कारिकायाम् उक्तम् अस्ति किल प्रयोज्यकर्तुः प्रधान कर्म भवति। अतः एव मानवक प्रधान कर्म। अत्र कः संशयः? अस्तु महोदय। द्वितीयवाक्यम् अध्यापकः छात्रं विषयं ज्ञापयति। अत्र या धातु कीदृशः धातुः? अकर्मक धातुः अन्या। अहं धर्मं जानामि धर्मं न च मे प्रवृत्तिः। ज्ञा धातु सकर्मक धातु कथम् अकर्मकः भवति? ज्ञा धातुः ज्ञानार्थक धातुः बुद्ध्यर्थक धातुः सकर्मक धातुः। निजन्त प्रयोगे पुक् आगमः भवति। आकारान्त धातूनां नी परे पुक् भवति। आतां नौ पुक् नौ इति सूत्रमस्ति किल। तेन पुक् आगमः ज्ञापि ज्ञापे ज्ञापय ज्ञापयति। छात्रः विषयं जानाति इति अन्यन्तवाक्यम्। निजन्तवाक्ये अध्यापकः छात्रं विषयं ज्ञापयति। अत्र प्रधान कर्म भवति अन्यन्त कर्तुः प्रयोज्य कर्तुः प्रधान कर्म भवति। गौण कर्म विषय
प्रयोजककर्ता अध्यापकः अध्यापकः कर्मणि प्रयोगे कर्मणि पठितम्। प्रयोगे अध्यापकेन छात्रः विषयं ज्ञाप्यते अथवा अध्यापकेन छात्रं विषयः ज्ञाप्यते। इति वाक्यविकल्पेन वाक्यद्वयमस्ति किल विकल्प अध्यापकेन छात्रः अत्र प्रधानकर्म उक्तं भवति अतः प्रथमा गौणकर्म अनुक्तम् अतः द्वितीया यदि गौणकर्म उक्तं भवति विषयः ज्ञाप्यते अध्यापकेन तर्हि प्रयोज्यकर्म प्रधानकर्म द्वितीया विभक्तौ भवति अनभिहितत्वात् अनभिहिते कर्मणि द्वितीया इति बुद्ध्यर्थकधातूनाम् उदाहरणम् अनन्तरं गणेश अक्षार्थक भक्ष्यार्थक धातवः माता पुत्रं क्षीरान्नं भोजयति। ये कर्तरि प्रयोगः अस्ति। ये अन्यत्र व्यवस्था अस्ति। अत्र अत्र पुत्रं प्रयोज्यकर्ता पुत्र प्रयोज्यकर्ता अस्ति अणिकर्ता अस्ति। तत्र इस वाक्ये द्विकर्मक धातु एव अस्ति पुत्र अनि तथा क्षीरान्नं विकर्मक धातु इव अस्ति। अत्र पुत्र क्षीरम् अत्र प्रधानकर्म पुत्र अस्ति अणिकर्ता प्रयोजकर्ता प्रधानकर्म अस्ति इव। सो गौणकर्म क्षीरम् अस्ति क्षीरं भवति। भुज् धातु भक्ष्यार्थक धातु अस्ति। सो गतिबुद्धि प्रत्यवसानार्थ अत्र पुत्रं यानी पुत्रम् अणिकर्ता कर्म पुत्र अणिकर्ता प्रयोजकर्ता पुत्रः गतिबुद्धि प्रत्यवसानार्थ सूत्रेण प्रयोजकत्वं कर्मत्वम् अस्ति। कर्मत्वं द्वितीया विभक्ति अस्ति पुत्र। सो पुत्रम् इति पुत्रं सो क्षीरं कर्म अस्ति क्षीरं द्वितीया कथं द्वितीया कर्मणि कर्तुः ईप्सिततमं कर्म तेन कर्मत्वं भवति अनभिहिते कर्मणि द्वितीया इत्यनेन सूत्रेण द्वितीया विभक्ति। अतः वाक्यं माता पुत्रं क्षीरं भोजयति भुजधातोः निजन्तरूपं। भुजधातु कस्मिन् गणे वर्तते सप्तमगणे रुद्धादिगणे वर्तते। उभयपदी धातुः सहना भवतु सहनो भुनक्तु अस्ति भुञ्जते अपि अस्ति रूपम् उभयपदी निजन्ते भोजयति अथवा भोजयते अपि वक्तुं शक्यते भोजयति। इदानीं कर्मणि प्रयोगे माता पुत्रः क्षीरं भोज्यते द्विरूपम् अस्ति। मात्रा पुत्रं क्षीरं भोज्यते। अत्र वक्ष्यानुसारं
अर्थानुसारं विवक्षा विवक्षा वक्तव्यविवक्षानुसारं विवक्षानुसारं पुत्रः इस् डिनोटेड और अनडिनोटेड. प्रयोज्यकर्तुः प्रधानकर्म अस्ति. प्रधानकर्म यदि उक्तम् अस्ति प्रधानकर्म तत्र प्रथमा विभक्ति अस्ति भवति. प्रथमाविभक्ति प्रथमा विभक्ति अस्ति. कथं प्रथमाविभक्ति केन सूत्रेण? प्रातिपदिकार्थे प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण प्रथमा विभक्तिः. यतो उक्तं भवति तस्य प्रथमा विभक्ति प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा सूत्रेण एव भवति. तृतीया चेत् कर्तृकरणयोः तृतीया, द्वितीया चेत् अकथितं च अथवा प्रयोज्यकर्तुः कर्मत्वम् अथवा कर्तुः ईप्सितत्वं कर्म इति सूत्रेण कर्मसंज्ञा. कर्मणः द्वितीया विभक्तिः अन्नभिगिते द्वितीया. एवमेव सर्वत्र. वक्ष्यानुसारं पुत्रः अनडिनोटेड अस्ति. पुत्र न तु पुत्रः, पुत्र वक्तुः इच्छानुसारं यदि पुत्रः यदि प्रधान प्रयोज्यकर्तुः यदि प्रयोज्यकर्ता अनभिगितः भवति, अनभिगितः प्रयोज्यकर्ता अनभिगितस्य का विभक्तिः? अनभिगितकर्म द्वितीया. तदेव अस्य द्वितीयवाक्ये मात्रा पुत्रम्. प्रथमवाक्ये प्रयोज्यकर्ता अभिगितः, द्वितीयवाक्ये प्रयोज्यकर्ता अनभिगितः. यदा प्रयोज्यकर्ता इत्युक्ते प्रधानकर्म, यदि प्रधानकर्म उक्तं भवति तर्हि गौणकर्म अनुक्तम्. यदि प्रधानकर्म अनुक्तं भवति तर्हि गौणकर्म उक्तं द्वितीयवाक्ये. अतः द्विवाक्यं. प्रथमवाक्ये पुत्रः उक्तं, प्रयोज्यकर्म उक्तं. द्वितीयवाक्ये प्रयोज्यकर्म अनुक्तं, प्रधानकर्म अनुक्तं. इच्छानुसारं कारिकायाम् अस्ति किल बुद्ध्यर्थक वक्ष्यार्थक. कारिकानुसारेण रूपद्वयम्. तद्वत् एव द्वितीयवाक्यं पठतु. आशयति अश्धातोः यन्तरूपम्. श्रीहरिः देवान् अमृतम् आशयति. अश् धातु भक्ष्यार्थक धातु अपि अस्ति. अश् धातु कस्मिन् गणे वर्तते? सप्त. न तु रुद्धादिगणे, न तु रुद्धादिगर धातु. अश्नाति, अश्नीतः, अश्नन्ति उभयपदी. अशु इति चिन्तयामि ऊदित् धातुः. अश्नाति, जानाति, क्रीणाति, गृह्णाति. स्वादिगण न. नो नैन् न. नो फैव् न. क्षम्यतां. नो फैव् न. नैन् न. त्रयादिगण धातुः. नवमगण धातुः अश् धातुः. अश्नाति. अश् प्लस् निच् अतो पदायाः वृद्धिः इति सूत्रेण आश् भवति. आश्, आशी, आशे, आशय, आशयति इति रूपम् भवतु. पठतु महोदय. देव अमृत देव प्रधान. अन्यन्तरूपं कथं भवति वाक्यस्य? अन्यन्तवाक्यं श्रीहरिः देवान् अमृतम् आशयति इति निजन्त
वाक्यम् अन्यन्तवाक्यम् देवाः देवाः अमृतं हम्म, हम्म, अ, अश्नन्ति अश्नन्ति देवाः देवाः अमृतम् अमृतम् अश्नन्ति अश्नन्ति निजन्तवाक्यं श्रीहरिः देवान् अकथितं च इति सूत्रेण अन्यन्तकर्तुः कर्मत्वम् अतः द्वितीया देवाः इति बहुवचनम् अतः देवान् भवति श्रीहरिः देवान् अमृतम् अमृतम् एव आशयति इति न्यन्तवाक्यम् अत्र प्रधानकर्म कः प्रधानकर्म किं गौणकर्म किं प्रधानक देव अमृत गौणकर्म अस्ति गौणकर्म कर्मणि प्रयोगे पठतु एतत् सर्वम् श्रीहरि अस्माभिः दृष्टमेव पूर्वं विस्तारेण दृष्टम् श्रीहरि श्रीहरिणा देवाः अमृतम् आश्यन्ते आश्यन्ते किमर्थम् आश्यन्ते प्रयोज्यकर्तुः का विभक्तिः प्रधानकर्मणः का विभक्तिः का किं वचनं प्रधानकर्तु प्रथमविभक्ति अस्ति बहुवचने अस्ति बहुवचन अस्ति अतः आश्यन्ते आश्यन्ते द्वितीयवाक्ये अमृतं एकवचने प्रधान सारी इट इज उक्- प्रथमविभक्ति अस्ति अमृतम् हम्म, एकवचनम् एकवचनम् अमृतम् एकवचनमस्ति तत्र आश्यते आश्यते द्वितीयवाक्ये गौणकर्म अभिहितं भवति अभिहितत्वात् आश्यते तिङ्सामानाधिकरण्यम् द्वितीयवाक्ये कर्मानुसारमेव क्रियापदस्य पुरुषः अथवा वचनं भवति अमृतम् इति प्रथमपुरुषः एकवचनम् अतः आश्यते प्रथमवाक्ये देवाः इति प्रथमपुरुषः लघुवचने अस्ति अतः आश्यन्ते प्रथमवाक्ये देवाः इति प्रयोज्य कर्तुः प्रधानकर्म अस्ति प्रधानकर्म उक्तं भवति अतः प्रथमा विभक्तिः गौणकर्म अनुक्तं भवति द्वितीयवाक्ये अमृतम् उक्तं भवति गौणकर्म उक्तं भवति प्रधानकर्म अनुक्तं भवति अनुक्तत्वात् अनभिहिते कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिः प्रधान गौणकर्म उक्तं भवति अमृतं प्रातिपदिकातलिङ्गपरिमाणवचन मातृप्रथमा इति अतः तदनुसारं क्रियापदस्यापि एकवचनत्वम् आश्यते अमृतम् आश्यते देवाः आश्यन्ते इति किल तृतीयवाक्यं पिता बालं क्षीरं पाययति कः धातुः पादातु पादतु पाने बालं क्षीरं पिबति न्यन्तावस्था अस्ति बालः क्षीरं पिबति सम्यक् बालः बालः क्षीरं पिबति पादातु पार् अक्षरे अपि अस्ति किन्तु अत्र पाने इति धातु कस्मिन् गणे वर्तते पा धातु द्वादिगणे एव पादातोः रूपं किं भवति पिब् भवति किल शितिप्रत्यये परे यथा धातोः रूपं तिष्ठ भवति स्ताधातोः तिष्ठ पादातोः पिब् ग्राधातोः जिघ्र द्माधातोः धम् दम इति रूपाणि किल पा इति प्रथमगणधातुः शितिप्रत्यये परे धातोः स्थाने आदेशः भवति पिब् आदेशः पिब इति आदेशः भवति तेन पिबति इति रूपम्
कर्मणि निजन्तप्रयोगे पा प्लस आकारान्त धातुः। अत्र पाधातोः विषये सूत्रमस्ति। युक् आगमः भवति। पा पाय् पायुक् पाय् प्लस निच् पायि इति पायि निजन्तधातुः। निजन्तधातूनां लट् लकार रूपं प्रथमपुरुष एकवचनं पाययति। पायि पाये पाय पाययति इति। पाधातोः युक् आगमः। आकारान्त धातूनां पुक् आगमः भवति। आतां पुक्नौ इति सूत्रमस्ति। अर्ति ह्री इति एकं सूत्रमस्ति। सप्तम अध्याये चिन्तयामि तृतीयपादे अस्ति। तत्र एव 37 7337 तत्र सप्तम अध्यायस्य तृतीयपादे सप्तत्रिंशत्तम सूत्रं। तत्रैव पश्यतु एकम् अन्यसूत्रमपि अस्ति। अर्तिह्री विलि री क्नु इक्ष्वा याताम् इत्युक्ते आतां पुक् नौ आताम् इत्युक्ते आकारान्त धातूनां पुक् आगमः भवति। नौ परे नौ इत्युक्ते निच् परे। 36 38 सप्तत्रिंशतम सूत्रं पश्यतु। तत्र शाच्छासाह्वा व्या वे पाम् इति अपवादरूपेण अत्र एते अपि आकारान्तदातवः किल। शा छा सा ह्वा पा अपि अस्ति। वे अपि इति वेञ् इति धातुः। आदेशः उपदेशे अशीति सूत्रे वे इति एकारस्य स्थाने आकारः आदेशः भवति। वा एव भवति। अतः आकारान्त धातुः एव। निच् नौ परे किं भवति। युक् भवति न तु पुक् युक्। अतः निजन्त रूपं भवति पायि किल। पायि पाये पाययति। कः पाययति। गणेश महोदय। बालः पाययति पिता पाययति बालः पिता पाययति बालः पिबति पिबति पिता पाययति पाय बाल अत्र प्रयोजककर्म। प्रधानकर्मत्वं कथं भवति केन सूत्रेण। पिता बालम् अस्ति किल। बालमिति द्वितीया विभक्ति बालशब्दस्य इत्युक्ते कर्म भवति। कथं कर्म भवति। बालशब्दस्य कर्मत्वं गतिबुद्धि गतिबुद्धि प्रत्ययः अन्यन्तकर्तुः कर्मत्वं भवति। कर्म अन्यन्तकर्ता कर्मसंज्ञां प्राप्नोति गतिबुद्धि प्रत्ययवसानात् सूत्रेण। कर्मत्वात् अत्र कर्मत्वात् कर्तरि प्रयोगे अनभिहिते द्वितीया कर्मणि द्वितीया इति सूत्रे तृतीया भवति। क्षीर इति प्रातिपदिकं गौणकर्म। तत्तु गौणकर्म कर्तुः ईप्सिततमं कर्म अनभिहिते कर्मणि द्वितीया तेन द्वितीया। अतः द्विकर्म अस्ति। तेषु तयोः एकं प्रधानकर्म अनिकर्ता प्रयोजकर्ता। द्वितीयं गौणकर्म। इदानीं कर्मणि रूपं कथं भवति। वदतु महोदय। पित्रा बालः क्षीरं पाय्यते अथवा पित्रा बालं क्षीरं पाय्यते। पक्षानुसारम् इच्छानुसारं द्विरूपम् अस्ति। यदि बालः अभिहितः अस्ति प्रथमा विभक्ति भवति। पित्रा बालः क्षीरं कर्म द्वितीया विभक्ति भवति। अनभिहिते द्वितीया।
सेकेंड केस हम्म, बालः अनभिहित भवति, क्षीर अभिहित प्रथम, सो क्षीरं प्रथमा विभक्ति भवति, बालः द्वितीया विभक्ति, अनभिहितम्। अनभिहितम् अनभिहित कर्तुः अनभिहित कर्तुः द्वितीया अनभिहितं प्रयोज्य कर्तुः। प्रयोज्य कर्तुः। इदानीं तृतीय उदाहरणं पार्वती निजन्त अद् धातुः अद् धातुः अपि दक्षात् धातुः किल अद् अदने अदने अदादिगणे अदादिगणस्य प्रथमधातुः अद् अत्ति अतः अदन्ति इति रूपम् अत्ति अत् अदिति भक्षार्थधातुः किल भक्षार्थकः किमर्थं वार्तिकं पृथक् तत्र अस्ति वार्तिकमस्ति किं वार्तिकं वा किं सूत्रं वा वार्तिकं किल किं वार्तिकं वार्तिकम् आदिखाद्योर्न आदिकाद्योर्न इति वार्तिकेन किम् उक्तमस्ति मर्यते विस्मृतं वा सर्वं विस्मृतं वार्तिकेन किम् उक्तम् आदिकाद्योर्न इति कर्मसंज्ञा न भवति, कर्मसंज्ञा कस्य नन्तावस्था न्यन्तावस्थायां कस्य प्रयोज्यकर्तुः कर्मसंज्ञा नास्ति किल पठतु कर्मसंज्ञा नास्ति अतः का विभक्तिः प्रयोज्यकर्तुः कर्तरि प्रयोगे कर्मणि प्रयोगे अपि तृतीया विभक्तिः अत्र वार्तिकं ज्ञातव्यम् आदिकाद्योर्न पठतु निजन्त अद् धातुः देवदत्तः वटुना अन्नम् आदयति अन्यन्त रूपम् अन्यन्तवाक्यं वटुः अन्नम् अत्ति अत्ति अद् इति अदादिगणधातुः शप् भवति अनन्तरं शपः लुक् भवति अद् प्लस् टेत् अत्ति एव अत्ति ओके चर्त्वं भवति तर्हि च अत् अद् अत् भवति अत्ति इति रूपं वटुः अन्नम् अत्ति अन्यन्तप्रयोगे आदयति वटुना अन्नम् आदयति देवदत्तः कर्मणि अत्र वटु इति प्रधानकर्म अन्न इति गौणकर्म कर्मणि वटु न तु प्रधानकर्म भवति अत्र वार्तिकेन निषिद्धः भवति प्रधान कर्मत्वं निषिद्धं भवति वार्तिकेन आदिकाद्योर्न अतः एव रक्तवर्णे अस्ति वटु इति शब्दः ओके कर्मणि प्रयोगे देवदत्तेन वटुना अन्नम् आद्यते द्वितीयरूपम् अस्ति वा द्वितीयरूपं नास्ति यतः आदिकाद्योर्न इति वार्तिकेन द्वितीयवाक्यं नास्ति प्रयोज्यकर्तुः कर्मत्वं न भवति अतः वटुना एव एकम् एव कर्म अस्ति तदेव एकमेव कर्म कुत्र अस्ति प्रधान गौणकर्म इति अतः वटुना अन्नम् आद्यते पठतु पार्वती विशेषज्ञानार्थक धातवः पुरोहितः भक्तं हरिं दर्शयति तत्र दृश् धातु विशेषज्ञान गति बुद्धि अस्ति किल बुद्धि तत्र विशेषज्ञानार्थक कर्मणि प्रयोगे पश्यामः पुरोहितः भक्तं हरिं पश्यति
अन्यन्तरूपं भक्तः हरिं पश्यति। अन्यन्तवाक्यं पुरोहितः पुरोहितः भक्तं हरिं दर्शयति। दर्शयति। कर्मणि प्रयोगे कर्मणि प्रयोगे पुरोहितेन भक्तेन हरिः दर्श्यते। अत्र प्रधानकर्म किं गौणकर्म किं? प्रधानकर्म भक्त भवति, गौणकर्म हरिः भवति। हरिः भवति। अत्र वाक्यद्वयमस्ति वा कर्मणि प्रयोगे? वाक्यद्वयम् हा? अस्ति अस्ति। अस्ति वा? कुत्र कुत्र अस्ति? ज्ञानार्थक विशेष ज्ञानार्थक धातु विषये कारिका कारिकायां किम् उक्तं? बुद्ध्यर्थक बुद्धि बुद्ध्यर्थक भक्षार्थक शब्दकर्मकाणां यद्यपि दृष् धातु बुद्ध्यर्थक धातु तथापि विशेष ज्ञानार्थक धातु किल? विशेष ज्ञानार्थक धातूनां विषये तत्र किमस्ति? अस्माभिः दृष्टमेव विशेष ज्ञानार्थक धातु विषये दृष् धातोः दृशेश्च इति सूत्रमस्ति किल? दृश्यश्च दृशेश्च इति सूत्रं वा वार्तिकं वा? वार्तिकं। वार्तिकं। तेन किम् उक्तमस्ति? दृशेश्च इति सूत्रेण किम् उक्तमस्ति? कर्तुः ण्यन्तप्रयोगे कर्मसंज्ञा भवति। कर्तुः अन्यन्तकर्तुः ण्यन्तप्रयोगे कर्मसंज्ञा भवति। प्रयोज्य विशेष ज्ञानार्थक धातूनां विषये प्रयोज्य कर्तुः द्वितीय प्रयोज्य कर्तुः कर्मत्वं कर्मसंज्ञा भवति। प्रयोज्य कर्तुः विशेष ज्ञान अतः एव भक्तम् इति अस्ति कर्तरि प्रयोगे। दृशेश इति वार्तिकेन दृष् धातुः विशेष ज्ञानार्थक धातुः प्रयोज्य कर्तुः कर्मत्वं भवति अतः द्वितीया विभक्ति कर्तरि प्रयोगे। किन्तु कर्मणि प्रयोगे बुद्ध्यर्थक इति बुद्ध्यर्थक धातुषु विशेष ज्ञानार्थ धातूनां ग्रहणं नास्ति। विशेष ज्ञानार्थक धातूनाम् अतः कथं वाक्यद्वयं भवति? एकमेव वाक्यं। पुरोहितेन भक्तेन हरिः दृश्यते एव न तु भक्तम् अभक्तम् अपि न भवति। कथं ज्ञातुं? अस्माभिः दृष्टमेव पूर्वं। Karika doesn't apply here. Karika doesn't apply. Understand? प्रयोज्य कर्तुः कर्म विकल्पत्वं नास्ति। प्रयोज्य कर्तुः अतः किं भवति? का विभक्ति भवति? प्रयोज्य कर्तुः कर्मणि प्रयोगे तृतीया कर्तकर्णे तृतीया एव। कारिका तु बुद्ध्यर्थक धातूनां विषये ज्ञानार्थक धातूनां विहाय अन्य बुद्ध्यर्थक धातूनां भक्षार्थक धातूनां शब्दकर्मकानां धातूनाम् एव तत्र प्रयोज्य कर्तुः विकल्पेन किं भवति? प्रयोज्य कर्तुः उक्तं भवति विकल्पेन। प्रयोज्य कर्तुः कर्ता यदि प्रयोज्य कर्तुः अभिहितः भवति तर्हि गौणकर्म अनुक्तं भवति। प्रयोज्य कर्तुः इत्युक्ते प्रधानकर्म। यदि प्रधानकर्म अनुक्तं भवति प्रयोज्य गौणकर्म उक्तं भवति। तदेव कारिकया उक्तमस्ति। विशेष ज्ञानार्थक धातु विषये कारिकायाः प्रसक्तिः नास्ति। अतः
पुरोहितेन कर्मणि प्रयोगे प्रधानकर्मणः कर्तृकरणयोः तृतीया इति प्रधानकर्म इत्युक्ते प्रयोजकर्ता कर्ता एव किल कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया विभक्ति एव भवति पुरोहितेन भक्तेन हरिः दर्श्यते इति रूपम् एतत् तु पूर्वं दृष्टमेव विस्तारेण स्मर्तव्यम् अत्र पठतु अत्र दृष्टातोः दर्शयति इति रूपम् अन्यरूपमपि अस्ति निजन्ते किं तत् दर्शयते दृशोरात्मनेपदे इति वाच्यम् अस्ति वा दृशोरात्मनेपदे इति कुत्र अस्ति सूत्रं वा वार्तिकं वा वार्तिकं दृशोरात्मनेपदे इति वाच्यम् इति अस्माभिः दृष्टं दृष्टातोः आत्मनेपदे इति वाच्यम् अभिवादि दृशोरात्मनेपदे इति तत्र किम् उक्तं निजन्तधातूनां दृष्टातोः आत्मनेपद प्रत्ययः भवति वा इति विकल्पेन तत्र अभिवादि दृशोरात्मनेपदे वेति इति वार्तिकं वा इति विकल्पेन भवति अतः दृष्टातोः निजन्तरूपं दर्श्यते दर्शयति इति एकं रूपं दर्शयते इति अन्यरूपं दर्शयते किल अतः वाक्यं पठतु पुरोहितः भक्तं हरिं दर्शयते इति अत्र दृशोरात्मनेपदे इति वार्तिकेन दृष्टातोः आत्मने पदप्रत्ययः प्रत्ययं योजयित्वा दर्शयते इति रूपं भवतु प्रयोज्य कर्तुः कर्मत्वं भवति वा अत्र कर्मत्वं भवति पुरोहितः भक्तं कथं भवति दृशेश्च इति वार्तिकेन किं भवति यन्तदृष्टातूनां विषये प्रयोज्यकर्तुः कर्मत्वं इष्यते तेन पुरोहितः भक्तं हरिं दर्शयते पुरोहितः भक्तं हरिं दृश्यते प्रयोज्य कर्तुः कर्मत्वम् अकथितं च इति तत्र तस्य वार्तिकमेव किल शेश्च प्रयोज्यकर्तुः कर्मत्वम् इष्यते अतः पुरोहितः भक्तं हरिं दर्शयते इति रूपम् पुरोहितः भक्तेन हरिं दर्शयते इति रूपम् अस्ति वा नास्ति वा तत् वक्तव्यं चिन्तनीयं चिन्तयित्वा वदतु अस्य मञ्जुषायां केचित् दोषाः अपि सन्ति तत्तु चिन्तयित्वा वक्तव्यं पुरोहितः भक्तं हरिं दर्शयति इति कर्तरि यन्तकर्तरि वाक्यं कर्मणि प्रयोगे द्विवाक्यम् अत्र दत्तम् अस्ति पुरोहितेन पुरोहितः भक्तं हरिं पुरोहितः भक्तं हरिं दर्शयते इति भक्तं कर्मणि प्रयोगे पुरोहितेन कर्मणि रूपम् अनन्तरं पश्यामः कर्तरि रूपं वदतु कर्तरि पुरोहितः भक्तं देवं दर्शयते इति एकं रूपम् अन्यरूपम् अस्ति पुरोहितः भक्तेन हरिं दर्शयते कथं भवति भक्तेन अत्र विकल्पस्थम् अस्ति वा प्रयोज्य कर्तुः गतिबुद्धि is not there दृश्येश्च इति वार्तिकेन किम् उक्तम् अस्ति दृश्येश्च इति वार्तिकेन किम् उक्तम् अस्ति
च इत्यनेन हम्म, अन्यन्तकर्तुः ण्यन्तप्रयोगे हम्म। कर्मसंज्ञा प्राप्नोति। कर्मसंज्ञा अन्यन्त अ, कर्तुः कर्मसंज्ञा भवति विकल्पेन वा अथवा कथम्? विकल्पेन नास्ति। यदि भवति चेत् कथं भक्तेन इति रूपं भवति? भक्तेन इति द्वितीयरूपं न भवति कर्तरिप्रयोगे। कृपया पश्यतु विशेष दृशे दशेश्च इति अत्र अस्माभिः दृष्टमेव पूर्वम्। अत्र पश्यतु बालः अत्र पश्यतु बालः बालकः अस्माभिः दृष्टं बालकः शिशुं शुनकं दर्शयते। बालकः शिशुना कर्तरि शिशुना शुनकं दर्शयते। तत् वाक्यद्वयमस्ति। हम्म। कथं शिशुना तदेव अत्र उक्तमस्ति दशेश्च। यदि दृशोरात्मनेपदे वा इति वाच्यं सूत्रे कुत्र अस्ति? चिन्ते अत्र अस्ति वा कुत्र अस्ति अन्वेष्टव्यम्। अत्र पश्यतु पुरोहितः भक्तं देवं दर्शयते। दर्शेश्च इति सूत्रेण प्रयोज्य कर्तुः कर्मत्वम् अतः भक्तं पक्षे अन्यन्तवस्थायां यः कर्ता सः न्यन्तवस्थायाम् अभिवादिदृशोरात्मनेपदे वेति वाच्यमिति वार्तिकेन विकल्पेन वा इति अस्ति किल? तदेव मया उक्तं वा इति विकल्पेन इति। विकल्पेन किं कर्मत्वं? यदि कर्म न भवति तर्हि किं भवति? तृतीया विभक्ति। तृतीया विभक्ति तदेव अत्र उक्तम्। आत्मने यदि दृष्टातोः निजन्तरूपम् आत्मने पदरूपम् अस्ति दृष्टातोः तर्हि विकल्पेन कर्मत्वम् इष्यते प्रयोज्य कर्तुम्। अतः एव भक्तेन अथवा भक्तम् इति वाक्यद्वयमस्ति। कर्तरि एव वाक्यद्वयं पुरो दर्श्यते चेत् भक्तः अथवा भक्तेन इति। न तु परस्मै रूपं परस्मै रूपे आत्मनेपदरूपे एव। अतः एव अत्र मञ्जूषायां ततः अस्ति दर्शयते पुरोहितः भक्तं हरिं दर्शयते। पुरोहितः भक्तेन हरिं दर्शयते। आत्मनेपदे वा इति वाच्यम् इति वार्तिकेन आदि दशोरात्मनेपदे वा इति वाच्यम्। यदि दृष्ट्या तु आत्मनेपदे प्रयुज्यते तर्हि प्रयोज्यकर्तुः विकल्पेन कर्मत्वं भवति। अतः एव वाक्यम् दशोरात्मनेपदे वा इति वाच्यं तेन। तत्र प्रथमवाक्ये भक्तशब्दस्य प्रधान कर्मत्वं हरिशब्दस्य गौणकर्मत्वम् अस्ति। तेन किं भवति कर्मणि प्रयोगे? पुरोहितेन भक्तेन हरिः दर्श्यते। विशेष ज्ञानार्थक धातुः। अतः प्रयोज्य कर्तुः कारिका द्वारा बुद्ध्यर्थक धातु विशेष ज्ञानार्थ धातूनां ग्रहणं नास्ति। अतः भक्तेन एव ततो विकल्पत्वम् अस्ति। कृपया अवगम्यताम्। पुरोहितेन भक्तेन हरिः दर्श्यते। अवगच्छन्तु। अत्र वाक्यद्वयं नास्ति। किमर्थं नास्ति? कर्मणि प्रयोगे अस्माकं प्रमाणं किं? कारिकायाम् उक्तम् अस्ति बुद्ध्यर्थक भक्ष्यार्थक शब्दकर्मकानां धातूनां विषये प्रयोज्यकर्तुः विकल्पेन
कर्म विकल्पेन प्रयोज उक्तत्वम् दृश् धातुः न तु बुद्ध्यर्थक धातुषु अस्ति किल विशेष ज्ञानार्थक धातूनां ग्रहणं नास्ति बुद्ध्यर्थक धातुषु अतः एकमेव रूपम् तत्र किं भवति भक्तेन एव भवति भक्तेन हरिः दर्शयते एव पुरोहितेन भक्तेन हरिः दर्श्यते इति एकम् एव रूपम् अवगच्छन्ति वा हाँ, कारिकायां किम् उक्तं बुद्ध्यर्थक इत्युक्ते तत्र विशेष ज्ञानार्थक धातूनां विकल्पेन विशेषक ज्ञानार्थक धातूनां ग्रहणं नास्ति तत् विगाय केवलं बुद्ध्यर्थ धातुः एव दृश् तथा स्मृ ग्रा इति एतेषां धातूनां तत्र स्वीकरणं नास्ति केवलं बुद्ध्यर्थक धातोः विषये एव प्रयोज्यकर्तुः विकल्पत्वम् अस्ति कर्मविकल्पत्वं न तु वक्तानुसारं दृग्धातोः विषये न तद्वत् एव ग्राधातोः अथवा स्मृधातोः अन्य विशेष ज्ञानार्थक धातूनां विषये अतः एव एकम् एव वाक्यं पुरोहितेन भक्तेन हरिः दर्श्यते अत्र एतत् ज्ञातव्यं कर्तरिप्रयोगे त्रीणि वाक्यानि सन्ति अथवा कर्तरिप्रयोगे द्विवाक्यमस्ति आत्मनेपदे ण्यन्त दृष्टातोः आत्मनेपदरूपे किन्तु कर्मणि प्रयोगे एकमेव वाक्यम् अन्यत्र कर्मणि प्रयोगे वाक्यद्वयमस्ति विकल्पेन किल कर्तरिप्रयोगे एकमेव वाक्यं किन्तु दृष्टातोः आत्मनेपद रूपविषये कर्तरिप्रयोगे द्विवाक्यं कर्मणि प्रयोगे एकमेव वाक्यम् अवगम्यते हाँ, गणेश ऋधातुः ऋधातुः सूत्रमस्ति वा ऋधातोः विषये हृ क्रो अन्यतरस्याम् ऋक्रो अन्यतरस्यम् अस्ति सो हृ धातु गत्यर्थक धातु नास्ति परन्तु सूत्रेण सूत्रेण ये गत्यर्थक धातु इव भवति विकल्पेन न तु गत्यर्धातुः इव इव कृ धातोः ऋक्रो अन्यतरस्यम् इति सूत्रमस्ति तेन एव न तु गत्यर्थक धातुः इव ऋक्रो अन्यतरस्यम् इति पृथक् नेक्स्ट सूत्र सूत्रमस्ति पृथक् सूत्रमस्ति किल अतः ऋधातोः विषये विकल्पत्वम् अस्ति प्रयोज्य अनिकर्ता प्रयोजकर्तुः कर्मत्वम् अतः कर्तरिप्रयोगे पठतु स्वामी भृत्यम् अथवा भृत्येन कटं हारयति सो भृत्यः कटं हरति दट् इस् न्यन्तावस्था अन्यन्तावस्था स्वामी अन्यन्तावस्था न तु न्यन्तावस्था भृत्यः कटं हरति अन्यन्तावस्था न्यन्तावस्थायां स्वामी भृत्यं कटं हारयति अथवा भृत्येन कटं हारयति अन्यतरस्य विकल्पेन कर्मणि प्रयोगे स्वामिना भृत्येन कटः हार्यते अत्र एकमेव वाक्यमस्ति एकमेव अस्ति भृत्येन कर्मत्वमस्ति कारिकायां प्रसक्तिः अत्र नास्ति ऋधातुः कुत्र अस्ति कारिकायां बुद्ध्यर्थक भक्षार्थक शब्दकर्मक धातूनाम् एव तत्र
तद्विषये एव तत्र उक्तमस्ति। धातोः विषये उक्तं वा कारिकायां? न, तत्र कारिकायाः प्रसक्तिः नास्ति एव। अवशिष्टधातुः भवति अन्ये इव अन्ये धातवः एव। अतः कारिका अत्र कारिकायाः प्रसक्तिः नास्ति एव। नास्ति। अतः किं भवति? स्वामिना वृत्त्येन कटः आर्यते एव। प्रयोज्यकर्तुः कर्मत्वं नास्ति एव। नास्ति। अतः वृत्त्येन एव तृतीया विभक्तिः। कर्तरि प्रयोगे विकल्पेन कर्मत्वम् अस्ति। कर्मणि प्रयोगे किं भवति? प्रसक्तिः नास्ति। कर्मणि प्रयोगे प्रधानकर्म प्रयोजकर्ता अत्र प्रधानकर्म न भवति। कटः एव कर्म, कटः आर्यते, वृत्त्येन कटः आर्यते एव इति रूपम्। यत् गतिबुद्धिप्रत्यवसानार्थ अथवा ऋग्रोऽन्यतरस्याम् इति सूत्रेण यत् प्रधान अथवा प्रयोज्यकर्तुः प्रधान कर्मत्वं विहितमस्ति। प्रधानकर्म विहितम् अस्ति। अतः कर्मत्वात् अनभिहितकर्मणि इति द्वितीया। कर्मणि प्रयोगे किं भवति? अन्येषां धातूनां विषये कर्मणि प्रयोगे प्रयोजककर्तुः तु तृतीया विभक्तिः एव। प्रयोज्यकर्तुः का विभक्तिः? तृतीया, तदपि तृतीया एव। कर्तृकर्मणि तृतीया एव। कर्तृकर्मणि तृतीया इति प्रयोजककर्तुः अपि तृतीया, प्रयोज्यकर्तुः अपि तृतीया। प्रयोजकर्तुः कर्मत्वं नास्ति, अतः कर्तृकर्मणयोः तृतीया एव। एकमेव कर्म अस्ति, तत्तु तदेव प्रधानं, तदेव गौणं। तस्य का विभक्तिः भवति? कर्मणि प्रयोगे उक्तत्वात् प्रथमा। अतः कटः आर्यते। स्वामिना वृत्त्येन कटः आर्यते इति रूपम् किल? अत्रापि द्रष्टुं शक्यते कर्तरि प्रयोगे वाक्यद्वयम् अस्ति, कर्मणि प्रयोगे एकमेव वाक्यं। ऋक्रोरन्यतरस्याम् इति सूत्रेण कर्तरि प्रयोगे रूपद्वयं, कर्मणि प्रयोगे एकमेव वाक्यम्। अवशिष्टधातूनां विषये किं भवति? सदा तत्र विस्तारेण अत्र उक्तम् अस्ति। अन्येषां धातूनां विषये प्रयोजकर्ता कदापि अभिहितः न भवति। अतः द्वितीया बुद्ध्यर्थकधातून्, भक्षार्थकधातून्, शब्दकर्मकधातून् विहाय येषां धातूनां प्रयोजकर्तुः कर्मत्वं सम्भवति, यथा गत्यर्थक अकर्मकधात कृ इत्यादयः तेषां तु लकारादिप्रत्ययेन प्रयोजकर्म एव उक्तं भवति। अतः तेषाम् अभिहितत्वात् प्रथमा विभक्ति एव भवति। एतेषाम् अवशिष्टानां धातूनां प्रयोगे गौणकर्मणः द्वितीया विभक्तिः भवति अनुक्तत्वात्। विहाय प्रयोजकर्तुः कर्मत्वं सम्भवति, तेषां लकारादि रूपेण Karika is Nijechaya, some Karika. That one only, Najit. येषां धातूनां कर्मत्वं न भवति, तेषां विषये नियमः। येषां धातूनां प्रयोज्य कर्तुः कर्मत्वं न सिद्ध्यति, तेषां लकारादि प्रत्ययेन अन्यन्तवस्थायां यत् शुद्धकर्म अस्ति तदेव उक्तं भवति। तत् कर्म विहितम् इत्यतः प्रथमा विभक्ति एव भवति। एतेषां धातूनां योगे प्रयोजकर्तुः तृतीया विभक्तिः एव भवति अनुक्तत्वात्।
कर्तव्यं यत् प्रयोजकर्ता कर्तृसंज्ञा न प्राप्नोति एव केनापि सूत्रेण अथवा वार्तिकेन इति कृत्वा तस्य प्रथमा विभक्तिः अथवा द्वितीया विभक्तिः नैव सिद्ध्यति। नैव सिद्ध्यति। अत्र अन्ये ये धातवः इति उक्तः कर्मत्वं विधीयते तेषां नियमः। एतत्तु अवशिष्टधातवः श्राव्यते पित्रा मानवतः कर्मणि प्रयोगरूपम्। अन्ये ये धातवः येषां कर्मत्वं वार्तिके विधीयते तेषां नियमः। बुद्ध्यर्थकधातुं विहाय येषां धातूनां प्रयोज्यकर्तुः कर्मत्वं सम्भवति यथा गत्यर्थकधातूनां तेषां लकारादिप्रयोजने कर्म तेषाम् अधीतत्वात् प्रथमा विभक्तिः। एतेषाम् अवशिष्टानां योगे गौणकर्मणः द्वितीया विभक्तिः भवति अनुक्तत्वात्। एकनिमिषं प्रयोजकर्म उक्तं भवति। बुद्ध्यर्थकधातून् भक्षार्थकधातून् शब्दकर्मकधातून् च विहाय येषां धातूनां प्रयोज्यकर्तुः कर्मत्वं सम्भवति यथा गत्यर्थक कर्मक धातवः ऋतृ इत्यादयः तेषां लकारादिप्रत्ययेन प्रयोज्यकर्म एव उक्तं भवति अतः तेषाम् अधिगितत्वात् प्रथमा विभक्तिः भवति। एतेषाम् अवशिष्टानां अवशिष्टधातूनां योगे गौणकर्मः द्वितीया विभक्तिः एव भवति अनुक्तत्वात्। यथा उदाहरणं देवदत्तेन भृत्यः कटं कार्यते। एकनिमिषम्। अत्र दोषः अस्ति। मंजुषायां स्वामी भृत्यं कटं कारयति कर्तरिप्रयोगे कर्मणि प्रयोगे भृत्य इति प्रयोज्य कर्तुः कर्मत्वं हृको अन्यतरस्याम् इति सूत्रेण भवति। अतः किं भवति अत्र मंजुषायां दोषाः सन्ति। अत्र ऋधातोः विषये एकनिमिषं चिन्तयामि। यथा कृधातुः ऋधातुः अत्र न तु वृत्त्येन कथं भवति कारिकायां न उक्तः किन्तु अवशिष्टधातूनां विषये ऋकोर् अन्यतरस्याम् इति सूत्रेण प्रयोज्यकर्तुः विकल्पेन कर्मत्वं इष्यते अतः भृत्य। कर्मणि प्रयोगे भृत्य इति प्रधानकर्म। कारिका अत्र कारिकायाः प्रसक्तिः न भवति। कारिकायाः विकल्पत्वम् उच्यते। तत् अत्र विकल्पत्वं न भवति केवलं भृत्यः एव प्रयोज्य कर्ता एव उक्तं भवति। प्रयोज्यकर्तुः कर्मत्वम् अस्ति प्रधानकर्म उक्तं भवति स्वामिना भृत्यः कटम् इति द्वितीया विभक्ति। कृपया चिन्तयतु। स्वामिना भृत्यः कटं हार्यते न तु भृत्येन। अस्माभिः पूर्वमेव उक्तं काचित् दोषाः सन्ति। स्वामिना भृत्यः कटं हार्यते इति कर्मणि रूपम्।
किल स्वामी भृत्यं कटं हारयति अथवा भृत्येन अत्र ऋकोरणतरस्याम् इति सूत्रेण प्रयोज्यकर्तुः कर्म विकल्पत्वम् अस्ति अतः भृत्यं वा भृत्येन कर्मणि प्रयोगे किं भवति तत्र स्वामी प्रयोजककर्ता प्रयोजककर्तुः तृतीया व्यक्तिः आर्यते अत्र भृत्य प्रधानकर्म वा न वा प्रधानकर्म एव ऋकोरणतरस्याम् इति सूत्रेण कर्मत्वम् इष्यते किल भृत्य प्रधानकर्म भवति भृत्यस्य प्रधानकर्मत्वं कटशब्दस्य गौणकर्मत्वम् कारिकायाः प्रसक्तिः नास्ति अतः किं भवति यत् प्रधानकर्मणः का विभक्तिः कर्मणि प्रयोगे उक्तं भवति अतः प्रथमा विभक्तिः प्रथमा गौणकर्मणः अनुक्तत्वम् अतः द्वितीय भृत्यः कटं हार्यते इति रूपम् Shamila Sharanji, हम्म at the end of the table, you have got this Avashishta Dhatavaha. So there, all the dhatus are given in That is Tritiya okay. Vibhakti. Avashishta dhatah, those dhatus which are not mentioned by any of the sutram. Gati buddhi pratyavasanartha, ऋग्वाणितरस्याम् अथवा वार्तिकेन ये धातवः न उक्ताः ते एव अवशिष्टाः धातवः. So there, अत्र इदानीं Pradhanama Karma then will become Prathama Vibhakti, isn't it? अवशिष्ट प्रधानकर्म Like in Hra, तत्र Hra is Pradhana Karma. तत्र कर्मणः कर्म ये उक्तं भवति अतः प्रथमा विभक्तिः तत्र द्विकर्म नास्ति एव तत्तु एकमेव कर्म भवति गौणकर्म तस्य प्रथमा विभक्तिः प्रयोजकर्तुः तृतीया एव भवति कदापि उक्तं न भवति अतः न तु प्रथमा विभक्तिः द्वितीया विभक्तिः न भवति कर्मसंज्ञा अभावात् अतः तृतीया एव भवति अवशिष्टधातूनां विषये तदेव अत्र उक्तमस्ति कृपया पश्यतु अवशिष्टधातूनां विषये अवशिष्टधातूनाम् इत्युक्ते ये धातवः सूत्रैः अथवा वार्तिकैः न उक्ताः ते येषां धातूनां प्रयोजकर्तुः कर्मत्वं न सिद्ध्यति तेषां लकारादिप्रत्ययेन अन्यवस्थायां यत् शुद्धकर्म अस्ति तदेव उक्तं भवति अतः तत् अभिहितं भवति प्रथमा विभक्तिः भवति कर्मणि प्रयोगे एतेषां धातूनां योगे प्रयोजकत्वं तृतीया एव भवति अनुक्तत्वात् तत्र कर्मयोः तृतीया स्मर्तव्यं यत् प्रयोजकर्ता कर्मसंज्ञां न प्राप्नोति केनापि सूत्रेण अथवा वार्तिकेन अतः प्रथमा वा द्वितीया वा न भवति एव तृतीया एव भवति अवशिष्टानां धातूनां हृ न तु अवशिष्टधातुः तत्तु उक्तं तत्तु हृ अन्यतरस्याम् इति सूत्रेण तत्र प्रयोजकर्तुः विकल्पेन कर्मत्वम् उच्यते किल अतः बुद्ध्यर्थक पक्षार्थक शब्दकर्मक धातुं विहाय येषां धातूनां प्रयोजककर्तुः कर्मत्वं सम्भवति ऋक्रोऽन्यतरस्याम् इति सूत्रेण कर्मत्वं सम्भवति विकल्पेन तेषां लकारादिप्रत्ययेन प्रयोजकर्म एव उक्तं भवति लकारादिप्रत्ययेन उक्तत्वात् का विभक्तिः प्रथमा एव अतः एव अत्र मजुषायां प्रथमा विभक्तिः स्वामिना भृत्यः इति भृत्यः कटं हार्यते इति रूपम् अवगम्यते. Yes. Yes, Shamila. It's not complicated, but it's get settled in it. Anyway, this is only for knowledge sake. Shamyatanji, if we take the second option, तत्र is it स्वामी the भृत्येन Dantayastha? तत्र भृत्येन कटः हार्यते इति रूपं भवति. स्वामिना भृत्येन कटः हार्यते इति रूपम्. स्वामिना भृत्येन मया तत् न अत्र लिखितम् अस्ति किमर्थं तत्तु स्पष्टमेव So that it will तत्तु be स्पष्टमेव Brithyena अतः न Kata. लिखितम्. स्वामिना भृत्येन कटः हार्यते. So only one vakya will be there. Okay. सुनन यदि स्वामी भृत्यं कटं हारयति कर्तरि
वाक्यस्य कर्मणि रूपं स्वामिना भृत्या कथं हार्यते स्वामिना भृत्येन कथं हारयति इति कर्तरिवाक्यस्य कर्मणि रूपं स्वामिना भृत्येन कटः आर्यते इति रूपं तत्तु स्पष्टमेव अतः एव मया लिखितम् Okay. तत्तु स्पष्टमेव किमर्थम् एकवारं लिखित्वा भृत्येन भृत्येन यत् भृत्येन एव अस्ति भृत्येन भृत्येन कटः भृत्येन कटः एव अस्ति कटः आर्यते तत् एतत् वाक्यं स्पष्टमेव अतः न लिखितं मया Okay. स्वामिना भृत्येन कटः कटम् इति कर्म अतः कर्मणि प्रयोग कटः भवति कटः आर्यते भृत्येन तृतीया एव अस्ति तृतीया एव स्वामी प्रयोजकर्तुः तृतीया इति रूपम् अवगच्छन्ति But in Karmane Prayoga, Bhrityena is not there, Noji. Only one sentence will be there. स्वामी भृत्येन कटं हारयति इति वाक्यं स्वीकृत्य तस्य वाक्यस्य कर्मणि रूपं वदतु प्रथमवाक्यस्य कर्मणि रूपं स्वामी भृत्यं कटं हारयति स्वामिना भृत्यः कटम् आर्यते Okay. द्वितीयवाक्यम् अस्ति तत्र विकल्पेन हृकृ अनेतरस्यम् इति विकल्पेन कर्मत्वम् इष्यते प्रयोज्य कर्तुः अतः अत्र स्वामी भृत्येन यदि कर्मत्वं नास्ति प्रयोजकर्तुः भृत्येन एव भवति भृत्येन कटं हारयति तस्य वाक्यस्य कर्मणि रूपं किम् वदतु स्वामिना भृत्येन कटः हार्यते तत्तु कारिकया भवति Usual one, yeah. तत्तु कारिकया रूपम् अस्ति तत्तु किं तत्तु वाक्यं तु सरलवाक्यमेव कटं कट इति कर्म कर्मण का विभक्ति भवति कर्मणि प्रयोगे प्रथम कटः हार्यते भृत्येन तत्तु तृतीया विभक्तौ एव अस्ति तस्य परिवर्तनं न भवति भृत्येन एव प्रयोजकर्ता स्वामी तस्य तृतीया प्रयोज स्वामिना इति स्वामिना भृत्येन कटः Written before it's correct only. Then Manjushayam, whatever was written is correct only. No need to change that. मया लिखितं तत्र भृत्येन इति तत् न शुद्धं भृत्यः इति रूपं स्वामिना भृत्यः कटम् आर्यते स्वामिना भृत्यः भृत्येन मया लिखितं स्वामिना भृत्येन कटः आर्यते इति मया लिखितं ओके तत् एतत् यदि एतत् वाक्यं स्वीकुर्मः तत्र शुद्धं भवति किन्तु मया एतत् वाक्यं स्वीकृत्य तत्र लिखितम् अतः अशुद्धम् इति उक्तम् Okay. If we write Bhrityena, then in Kartari, then in Karmani also it will come. Swamina Bhrityena Kataha. That will not change. Swamina Bhrityena Kataha. Swamina Bhrityah Katam. प्रथमवाक्यस्य कर्मणि रूपम् एतत् मया पूर्वं लिखितं भृत्येन कटः आर्यते इति लिखितं तत् वाक्यं तु एतत् वाक्यस्य कर्तरिवाक्यस्य कर्मणि रूपं नास्ति तदेव अशुद्धम् इति उक्तं मया द्वितीयवाक्यं मया न लिखितमेव इदानीमेव लिखितं किमर्थं तत्तु स्पष्टमेव अतः मया न लिखितं स्वामिना भृत्येन कटं हारयति इति कर्तरिवाक्यं तस्य कर्मणि रूपं तु जानीमः एव वयं स्वामिना भृत्येन कटः हार्यते एव इति रूपं तत् लेखनीमिति
आवश्यकं नास्ति किल, तत्तु स्पष्टमेव, अतः न लिखितं मया। किं लिखितं मया? स्वामिना भृत्येन कटः आर्यते इति लिखितम्, अतः एव उक्तं मया तत् अशुद्धम् इति। ओके। अथवा एतत् किं करणीयं? स्वामी वृत्तेन कटम् आरयति। अत्र कति कर्म अस्ति अस्मिन् वाक्ये? एकमेव। एकम् तत्र एक कर्म तु कट एव कर्म, प्रधान कर्म वृत्य न तो प्रधान कर्म। वृत्य शब्दस्य प्रधान कर्मत्वं नास्ति, केवलम् एकमेव कर्म, तत्तु कटशब्दः। कटशब्दस्य तस्य वाक्यस्य कर्मनिरूपं स्वामिना वृत्तेन कटः आर्यते। इदानीं पश्यतु वाक्यं। स्वामी भृत्यं कटं हारयति, तस्य रूपं भवति स्वामिना भृत्यः कटः आर्यते किल। मया किं लिखितं पूर्वं? स्वामिना भृत्येन इति लिखितं, तत् अशुद्धं, तदेव उक्तम् अशुद्धम् इति। कृ धातुः पठतु। कृ धातुः देवदत्तः यज्ञदत्तं यज्ञदत्तेन, दट् इस् ह्रीकृ अन्यतरस्य, कार्यं कारयति। कृ धातु हियर्। अत्रापि अन्यन्तवस्थायां यज्ञदत्तः कार्यं करोति, देवदत्तः कार्यं कारयति। अत्र ऋक्रोरन्यतरस्याम् इति सूत्रेण विकल्पेन कर्मत्वं प्रयोज्यकर्तुः, अतः वाक्यद्वयमस्ति। देवदत्तः यज्ञदत्तं कार्यं कारयति अथवा यज्ञदत्तेन कार्यं भवति चेत् यज्ञदत्त रिमेन्स् एस् ए कर्ता ओन्ली, नाट् कर्म। That's how it is. द्वितीयवाक्ये यज्ञदत्त प्रयोज्यकर्तुः कर्मत्वं नास्ति, कर्ता अस्ति, कर्ता एव अस्ति, कर्ता एव। अतः अत्र वाक्यं कर्मणि रूपं किम्? यथा पूर्वं तथा अत्र एव किल। देवदत्तेन अत्र प्रथमवाक्यम् एतत् पार्वतीजी अत्र पश्यतु, एतत् वाक्यं शुद्धं वा अशुद्धं वा? शुद्धम् अस्ति। एतत् वाक्यं शुद्धम् इति वक्तुं शक्यते द्वितीयवाक्यं स्वीकृत्य। अवशिष्टधातवः अवशिष्टधातूनाम् अवशिष्टधातवः इत्युक्ते ये धातवः न उक्ताः सूत्रैः अथवा वार्तिकैः, रिमैनिङ्ग्। अत्र प्रथमवाक्यमस्ति देवदत्तः यज्ञदत्तं कार्यं करोति, कर्तरि वाक्यं। तस्य कर्मणि वाक्यम् एतावत् भवति वा? न भवति। यज्ञदत्तस्य कर्मत्वम् अस्ति, अतः कर्मणि प्रयोगे तस्य का विभक्तिः? प्रथमाविभक्तिः एव भवति, यज्ञदत्तः। कार्यं तत्तु गौणकर्म, गौणकर्मणः का विभक्तिः? द्वितीया विभक्ति कार्यं कार्यते। द्वितीयवाक्यस्य रूपं तत्तु देवदत्तेन यज्ञदत्तेन यथा पूर्वं लिखितं तद्रूपं भवति। देवदत्तेन यज्ञदत्तेन इति तृतीया एकवचनं। कार्यं प्रथमा
उक्तत्वात् तथैव कर्मणि प्रयोगे उक्तम् अस्ति। उक्तत्वात् प्रथमा कार्यं कार्यते किल। देवदत्तेन यज्ञदत्तेन कार्यं कार्यते। One more document, previous one is there. In that Nijanta Dhatunam Kartari Karmani cha. कुत्र अस्ति? You have given, we have sent before. निजन्त Nijanta Dhatunam Kartari Karmani cha. In that you have given so many these things, Buddhyartaka, Bhakshyartaka, Shabdartaka, Anyesham Dhatunam Vishaye. In that Hru and Kru also you have given. भवतु। So same sentence only. Hru Dhatu, Kartari Prayoge, Swami Bhrutyam, Athva Bhrutyena, stroke Bhrutyena Katam Harayati. Same, I think, Anyesham Dhatunam. तदेव अत्रापि उक्तं स्वामी भृत्यं भृत्येन कटं हारयति कर्तरि स्वामिना भृत्यः कटं हारयते कर्मणि। भृत्यम् इति कर्म Bhrutyena is not there. No, only one sentence in Karmani. तत्तु स्पष्टमेव तदर्थं मया लिखितं। ओके जी। मञ्जूषायाम् इदानीमेव लिखितं तत्तु स्पष्टमेव भृत्य शब्दस्य कर्मत्वम् अस्ति अतः भृत्यः इति कर्मणि प्रयोगे प्रथमा। भृत्येन इति प्रयुज्यते भृत्येन एव भवति। कटशब्दस्य कटः इति प्रथमा विभक्तौ भवति। तत्तु स्पष्टमेव अतः न लिखितं। यत् स्पष्टं तस्य लेखनम् आवश्यकं वा? तद्वदेव अत्रापि मञ्जूषायाम् इदानीमेव लिखितं, पूर्वं न लिखितं। देवदत्तः यज्ञदत्तम् अथवा यज्ञदत्तेन कार्यं कारयति, देवदत्तेन यज्ञदत्तः कार्यं कारयते। यदि वाक्यम् अस्ति देवदत्तः यज्ञदत्तेन कार्यं कारयति, तत्र देवदत्तेन यज्ञदत्तेन कार्यम् इति प्रथमा विभक्तौ भवति। कर्म उक्तत्वात् कार्यते, कार्यं कार्यते। तत् स्पष्टम्। What I thought was, even if it is Yajnadattam or Yajnadattam. कथं भवति? यज्ञदत्तेन इति तृतीया विभक्तौ अस्ति, कर्मसंज्ञा नास्ति। कर्मणि प्रयोगे कथं यज्ञदत्तस्य उक्तत्वं भवति अस्ति? कथम् उक्तं भवति? न भवति किल। कर्मणि प्रयोगे यज्ञदत्तः उक्तं न भवति। यदि कर्म इति यज्ञदत्तेन इति तृतीया विभक्तौ तस्य कर्मणि प्रयोगे कर्तरि प्रयोगे तस्य रूपम् अस्ति। पश्यतु, कर्तरि प्रयोगे यत् प्रथमा विभक्तौ भवति कर्तरि प्रयोगे, कर्मणि प्रयोगे तत् द्वितीया विभक्ति भवति। एतावत् न। कर्म कर्तरि प्रयोगे कर्म कर्तरि प्रयोगे कर्ता उक्तम् अस्ति, अतः कर्मणि प्रयोगे तस्य अनभिहिते तृतीया। यत् अभिहितं भवति तस्य प्रथमा विभक्तिः। यत् अभिहितं भवति तस्य प्रथमा विभक्ति। प्रातिपदिकात् लिङ्गपरिमाणवचन प्रथम मात्रे प्रथमा इति यत् उक्तं तस्य प्रथमा। यत् अनुक्तं कर्म अनुक्तं चेत् द्वितीया, कर्तुः अनुक्तं चेत् तृतीया। यज्ञदत्तेन इति अनुक्तं, यज्ञदत्तेन इति अनुक्तमेव, अनुक्तकर्ता एव। अनुक्तकर्ता कर्तरि वा कर्मणि वा अनुक्तमेव भवति, यज्ञदत्तेन एव भवति किल। यथा उदाहरणं, कर्णस्य का विभक्ति भवति? कर्णकारकस्य तृतीया, संप्रदानस्य चतुर्थी किल। कर्णकारकस्य तृतीया कदा भवति? अनुक्तकर्ण, अनुक्तकर्णकारस्य कारकस्य तृतीया, अनुक्त संप्रदानस्य तृतीया, अनुक्त अपादानस्य पंचमी, सॉरी अनुक्त संप्रदानस्य चतुर्थी, अनुक्त अपादानस्य पंचमी, अनुक्त अधिकरणस्य सप्तमी। कर्मणि प्रयोगे करणकारकम् उक्तं वा? न। कर्मणि प्रयोगे कर्णस्य अनुक्तत्वमेव अस्ति। यथा कर्तरि तथा कर्मणि एव। अतः अनुक्तत्वात् कर्मणि प्रयोगे कर्णकारकस्य का विभक्तिः भवति? तृतीया एव।
कर्मणि प्रयोगे कर्म एव उक्तम् अस्ति, अतः कर्मणः एव प्रथमा विभक्ति। अन्यकारकस्य का विभक्तिः? तृतीया, चतुर्थी, पंचमी इति एतावत्। अनुक्त संप्रदानस्य चतुर्थी, अनुक्त अपादानस्य पंचमी, अनुक्त अधिकरणस्य सप्तमी। सप्तमी। यज्ञदत्तेन इति अनुक्तकर्ता एव, तस्य तृतीया एव भवति। कथं प्रथमा भवति? कर्मणि प्रयोगे न भवति किल, कदापि न भवति। तदेव गणेश महोदयेन उक्तम्, अवशिष्टधातुवत् किल। अवशिष्टधातूनाम् अवशिष्टधातुवत् इति उक्तं। किं महोदय, तदेव उक्तं किल। अवशिष्टधातूनां विषये यथा अस्ति, कदापि प्रयोज्यकर्तुः प्रथमा विभक्तिः वा द्वितीया विभक्तिः न भवति कर्मणि प्रयोगे, तृतीया एव इति अवशिष्टधातूनां विषये उक्तम् अस्ति। तद्वत् एव भवति अत्रापि, तत् स्पष्टमेव, अतः एव मञ्जूषायां न लिखितम्। So if we write one more sentence, then the confusion will not be there. कुत्र? अत्र मञ्जूषायाम् अत्र लिखितम् अस्ति किल। There it is. भवतु। शब्दकर्मक धातवः। शब्दकर्मकधातः अग्रिमकक्षायां पठामः। शब्दकर्मकधातः अस्माभिः एतत्तु सर्वं दृष्टमेव पूर्वम्। अभ्यासः करणीयः। अभ्यासवाक्यानि सन्ति, कानिचित् वाक्यानि, तत् कृत्वा स्पष्टं भवति। मञ्जूषायां धातूनां कर्तरि कर्मणि प्रयोगे धातूनां संक्षेपरूपेण दत्तः अस्ति, रूपाणि दत्तानि सन्ति। अत्र अस्मिन् पत्रिकायाम् प्रत्येकं धातोः कर्तरि रूपं कर्मणि रूपम् अत्रापि विस्तारेण उक्तम् अस्ति। एतदनुसारेण एव मञ्जूषावया रचिता अस्ति। यदि इच्छति चेत् अत्रापि वाक्यद्वयं लिखामि। दर्श्यते कार्य, ततो अत्र स्पष्टमेव, स्पष्टम् इति कृत्वा मया लिखितं। कर्तरि प्रयोगे इदानीं कर्तरि प्रयोगे स्वामी भृत्यम् अस्ति, अथवा भृत्येन भृत्यं स्वामी भृत्यं कटं हारयति, स्वामी भृत्येन कटं हारयति। कर्मणि रूपं किं? स्वामिना भृत्यः कटं हार्यते इति कर्मणि। कस्य? प्रथमवाक्यस्य कर्मणि रूपम्। द्वितीयवाक्यस्य लिखामः एतावत्। कर्तरि 1, क्षम्यतां, किम् अभवत्? एकनिमिषम्। वर्ड फाइल दृश्यते वा? कर्मणि 0, स्वामिना भृत्यः कटं हार्यते। 0 टु कर्तरि, तस्य रूपं स्वामिना भृत्येन कटं हार्यते। कटम् इति प्रथमा। कटः न तु कटं, कटः किल। कर्मणि कटः हार्यते। एतावदेव कृधातोः विषये। स्वामिना स्वामिना। एतत्तु कर्मणि 2, कर्तरि 1 कर्मणि 1, कर्तरि 2 कर्मणि 2, स्वामिना। तद्वदेव हृधातोः विषये अपि। अत्रापि किं भवति? कर्तरि 1 कर्तरि 2 कर्मणि 1 कर्मणि 2। देवदत्तः यज्ञदत्तं कार्यं कारयति इति कर्तरि।
अथवा देवदत्तः यज्ञदत्तेन कार्यं कारयति इति अन्यरूपम् इति वाक्यद्वयम् अस्ति। वाक्य 1 एतत् 02 कर्मणि तत्र अपि 01 and 02 कर्मणि रूपं देवदत्तेन यज्ञदत्तः कार्यं कार्यते अत्र देवदत्तेन इति तृतीया विभक्तिः। तत्रापि लिखितं तृतीया इति स्वामिना तृतीया द्वितीयेन न तु हारयति हार्यते कर्मणि घटः हार्यते तद्वत् अत्र देवदत्तेन यज्ञदत्तेन कार्यम् इति का विभक्तिः प्रथमा कार्यते इति रूपं कर्तरि वा कर्मणि वा कर्मणि टु इदानीं स्पष्टं वा? स्पष्टं वा? आं शञ्च। इदानीं समापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ धन्यवादः। धन्यवादः शञ्च। धन्यवादः जी। धन्यवादः शञ्च। धन्यवादः।